व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैः रंशयन् प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विचारः प्रचलति। अद्य निष्ठायां सेटि अयामन्ताल्वा येत्निष्णुषु ल्यपि लघुपूर्वात् इत्येतेषां सूत्राणां विचारः जायमानो वर्तते। तत्र निष्ठायां सेटि इति सूत्रविषये काशिकाकारः कथयति यत् निष्ठायां सेटि परतः णेर्लोपो भवति। अर्थात इडागम विशिष्टे निष्ठा संज्ञक प्रत्यये परे णेर्लोपः भवति। यथा कारितं हारितं गणितं लक्षितम्। अत्र कारिधातोः ण्यन्तकारिधातोः ण्यन्तहारिधातोः ण्यन्तगणिधातोः ण्यन्तलक्षिधातोः एतेभ्यः तप्रत्ययः भवति। तस्य निष्ठा संज्ञा वर्तते। बलादित्वात् अत्र इडागमः जायते अर्धात्कस्येड् बलादिति सूत्रेण। तेन कारि ईत हारि ईत गणि ईत लक्षि ईत इत्यवस्था भवति। अत्र निष्ठायां सेट् इति सूत्रेण अत्र णेर्लोपः जायते। तेन कार ईता हार ईता गण ईता लक्ष ईता इति जायते। वर्ण सम्मेलने स्वादिकारे च सति कारितं हारितं गणितं लक्षितम् इति भवति। इति एतस्य रूपं वर्तते। प्रश्नः भवति अत्र निष्ठायाम् इत्येव कथयेत् सेट् इति कथनस्य का आवश्यकता। तदा उच्यते सेटि नोच्यते चेर्हि संज्ञपितः पशुः अत्र दोषः स्यात्। कथमिति अत्र वादान्त शान्तपूर्ण इत्यादि सूत्रेण अत्र ज्ञपेः निपातनम् आश्रियते। तत्र निपातनात् तत्र अत्र भवति। तेन अत्र एवं अत्र कथितं वर्तते षेड् ग्रहणे क्रियमाणे अत्र दोषः न भवति। अतएव अत्र षेड् ग्रहणम् अत्र कृतं वर्तते। यतो हीड् ग्रहण सामर्थ्यात् हि पूर्वेणापि न भवति। पूर्वेणापि इत्युक्ते णेरनिटि इति सूत्रेण। सनिवन्तर्ध्र इति सूत्रेण अत्र ज्ञप धातोः विहितस्य निष्ठायाः अत्र वैकल्पिकः इडागमो भवति। यस्य विभाषा इति सूत्रेण अत्र निष्ठायां णेर् प्रतिषेधः भवति। एवं रूपेण अत्र काशिकाकारेण अयं विषयः विचारितः। पुनः अत्र विचारः भवति
अथ पुनः एकाचः इति तत्रानुवर्तते, एकाच इत्यस्य अनुवृत्तिर्भवति। तदा नित्यम् अत्र भवितव्यम् इडागमेन, एकाचः इत्यस्य अनुवृत्तेः सत्वात् अत्र नित्यम् अत्र इडागमेन भवितव्यं न तु वैकल्पिकेन इति षेट् ग्रहणम् अनर्थकम् इति कश्चन विचारः आयाति। तद्विषये अत्र काशिकाकारः स्वयमेव समाधानं वक्ति, तत् क्रियते कालावधारणार्थम्, अर्थात् कालावधारणार्थं तत्र क्रियते। इडागमे कृते णिलोपः यथा स्यात् तदर्थम् अत्र षेट् ग्रहणम् अत्र कालावधारणार्थं क्रियते। अकृते हि तत्र णिलोपे सति कारितम् इत्यत्र एकाचूतेन शब्दात् इति ईटः प्रतिषेधः प्रसज्येत, तस्य प्राप्तिर् न भवेत् इति कृत्वा अत्र षेट् ग्रहणम् अत्र कृतं वर्तते। एवं रूपेण अत्र एतस्मिन् सूत्र विषये काशिकाकारेण विचारितम्। अधुना वयं पश्यामः भाष्यग्रन्थम्। भाष्ये अत्र कीदृशः विचारः सम्प्राप्तः तावदुच्यते। अत्रापि तथैव विचारः आगतः। निष्ठायां सेट् इत्यत्र षेट् ग्रहणस्य का आवश्यकता वर्तते, किमर्थम् अत्र षेट् ग्रहणं कृतं वर्तते? उत्तरं तथैव, निष्ठायां षेट् ग्रहणम् अनिटि प्रतिषेधार्थम्, अर्थात् अत्र अनिडादौ परे अत्र अणेर्लोपः न भवेत्, अर्थात् सेट् निष्ठायां यत्र सेट् निष्ठा वर्तते तत्र णिलोपः स्यात्, अनिट् यत् निष्ठा तत्र न भवेत् इति कृत्वा अत्र सेट् ग्रहणम् अत्र कृतं वर्तते। निष्ठायां सेट् ग्रहणं क्रियते अनिटि प्रतिषेधो यथा स्यात्, अर्थात् अनिडादौ निष्ठायां सत्यां तत्र णेर्लोपो न भवेत् यथा संज्ञपितः पशुः। अत्र संज्ञपितः पशु इत्यत्र इडागमः नास्ति, अनिट् निष्ठा वर्तते। अत्रापि चेत् सेट् इति कथनं न स्यात् तर्हि अत्र यः णि वर्तते तस्य लोपः स्यात्, तेन संज्ञप्तः इति रूपं स्यात्, न तु संज्ञपितः। एतदर्थम् अत्र षेट् ग्रहणं करणीयम्। वस्तुतः अत्र वादान्त शान्त इत्यत्र ज्ञापेः निपातनम् आश्रयते, अर्थात् वैकल्पिकः णेर्लोपः अत्र कथितः, तेन ज्ञप्तः ज्ञपितः इति रूपद्वयं जायते। तत्र अयं विचारः यः आगतः ज्ञपिता इत्यस्य कृते वर्तते, अर्थात् यस्मिन् पक्षे णेर्लोपः अत्र वा दान्त शान्त इत्यादि सूत्रेण न भवति, तदा अनेन णिलोपे सति तत्रापि ज्ञप्त इत्येव रूपं स्यात्, न तु ज्ञपितः इति। एतदर्थम् अत्र कृतं वर्तते षेट् इति ग्रहणं। तेन षेट् ग्रहण सामर्थ्यात् अत्र णेर्लोपः न भवति इति प्रतिपादितं वर्तते। अग्रे तावत् अपरं वार्तिकमस्ति। निष्ठायां षेट् ग्रहणम् अनिटि प्रतिषेधार्थम् इति चेत् तत्सिद्धम्, अर्थात् निष्ठायां षेट् ग्रहणम् अतएव कृतं यत् अनिटि परे, अर्थात् अनिटि निष्ठायां सत्यां तत्र प्रतिषेधः स्यात्, अर्थात् तत्र णेर्लोपः न भवेत् इति कृत्वा इति यद् कर्तुं तत्सिद्धं, तत्तु षेट् ग्रहणात् विनापि सिद्धं भवितुमर्हति इति कथनस्य आशयः। कथं? तदा उच्यते भाष्यकारेण, निष्ठायां षेट् ग्रहणम् अनिटि प्रतिषेधार्थम् इति चेत् अंतरेणापि षेट् ग्रहणं तत्सिद्धम्, अर्थात् षेट् ग्रहणं विनापि तत्सिद्धं वर्तते। कथम्? अनिडभावात्,
अनिडः अभावात् अनिडत्वाभावः तत्र वर्तते। कथं? ननु च यस्य विभाषा इति ज्ञपेः इट् प्रतिषेधः, यस्य विभाषा इति सूत्रेण इडागमस्य प्रतिषेधः भवति। तदा उच्यते एकाचो हि प्रतिषेधः, अर्थात एकाचो हि सः प्रतिषेधः ज्ञपिश्च अनेकाच वर्तते, अतः तत्र दोषः नास्ति। कथम अनेकाच भवति? अर्थात ज्ञप धातु यदा स्वतंत्रः ज्ञप धातु भवति तस्माद् यदा त प्रत्ययः तदा तत्र किं भवति? इडागमस्य प्रतिषेधः भवति एकाच्त्वात्। किन्तु यदा णि प्रत्ययः भवति, णिच् प्रत्ययः, तदा ज्ञपि इति भवति। सनाद्यन्ताः धातवः इति सूत्रेण धातुसंज्ञायां जातायां ज्ञपि इति धातुः ण्यन्तः अत्र अनेकाच् भवति। तर्हि एकाचः प्रतिषेधः इत्यस्य प्रवृत्तिरेव न स्यात् इति कथनस्य आशयः। यत् कथं यस्य विभाषा इत्यत्र एकाचः इत्यस्य अधिकारः वर्तते, अधिकारत्वात् अत्रापि तस्य प्रवृत्तिः स्यात् यस्य विभाषा इति सूत्रेपि, तेन अत्र इडागमः न स्यात् इति कथनस्य आशयः। उच्यते एतस्मिन् विषये पुनः इड भावार्थं तु तन्निमित्तत्वात् लोपस्य। एवं भवान् यत् प्रतिपादयति यत् एकाचो हि सः प्रतिषेधः ज्ञपिश्च अनेकाच, अतः तत्र प्रवृत्तिर्न भवितुमर्हति। किन्तु अत्र एवमपि वक्तुं शक्यते किम्? इड भावार्थं तर्हि तन्निमित्तत्वात् लोपस्य। अत्र णेर्लोपः यः भवति तत् इड भावार्थं भवति। इड भावार्थं तर्हि शेट् ग्रहणं क्रियते यत् इट् स्यात्। कथं पुनः सेट् इत्यनेन इट् शक्यः भावयितुं? सेट् इति कथनेन इडागमस्य विधानं कथं कारयितुं शक्यते इति प्रश्नः। तदा उच्यते तन्निमित्तत्वात् लोपस्य। यतो हि णेर्लोपः तदैव स्यात् यदा इडागमः स्यात्। इडागमः नास्ति चेत् णिर्लोपोऽपि नास्ति। तर्हि अत्र इड निमित्तत्वात् लोपस्य अत्र इडागमः स्यात्। न अत्र कृते इटिणि लोपेन भवितव्यं। यावत् इडागमः न क्रियते तावत् णेर्लोपः एव न स्यात्। कथं भवितुमर्हेत्? किं कारणम्? उच्यते सेट् इत्युच्यते। निष्ठायां सेट् इति उच्यते। तो शेट् ग्रहण सामर्थ्यात् यावत् यदा इडागमः तदा णेर्लोपः, यदा इडागमः भावः तर्हि णेर्लोपः भावः। फलतः णिलोपार्थम् अत्र इडागमः करणीय एव इति भाष्यस्य आशयः। अत्र किञ्चित् विचारः प्रवर्तते तावत् कैयटस्य। कैयट विषयः तत्र कैयटः यत् अत्र प्रतिपादयति तद्विषये वयं विचारयामः कथं भूतं प्रतिपादनम् अत्र कैयटस्य वर्तते। कैयटः अत्र कथयति यत् इति कृते णिलोपः यथा स्यात् अकृते मा भूत् इति कालावधारणार्थम् अत्र शेट् ग्रहणं करणीयम्। अक्रियमाणे शेट् ग्रहणे कारित इत्यवस्थायां णिलोपश्च प्राप्नोति इडागमश्च प्राप्नोति। णेर्लोपस्य प्राप्तिः अत्र णेरनिट् इति सूत्रेण भवति, इडागमस्य प्राप्तिः अत्र भवति। तो नित्यत्वात् तत्र णिलोपः प्राप्नोति। तत्र कृते णिलोपे एकाचः इति ईट् प्रतिषेधः प्राप्नोति। एकदेश विकृतस्य अनन्यत्वात् स एव करोति भवति, अर्थात् स एव क्रियधातुः, अन्यः कश्चन नास्ति।
यस्य च लक्षणांतरेण निमित्तं विहन्यते न तद अनित्यम। यस्य च लक्षणांतरेण अन्य लक्षणेन निमित्तं विहन्यते निमित्तं नाश्यते तत् शास्त्रम अनित्यम न भवति। इत्येतस्य कार्यगत भावाभावापेक्षायां नाश्रीयते इति अनित्यः एव इडागमः अत्र भवति। इति तु णिलोपे क्रियमाणे न प्रवर्तेत। अर्थात यदा णेर्लोपः भवति तदा इडागमः न स्यात्। इति तु णेर्लोपे कृते क्रियमाणे न प्रवर्तेत इति इट् प्रतिषेधः निर्वृत्तस्य प्रतिषेधुम् अशक्यत्वात्। यदा इडागमः स्यात् तर्हि तस्य प्रतिषेधः न भवितुम् अर्हति। यदा भुक्तवन्तं प्रति मा भुक्तः किं तेन कृतं स्यात्। यः भुक्तवान् सम्यक्तया तं भवान् कथयतु मा भुङ्क्षो तर्हि तस्य किं स्यात्। स तु भोजनं कृतवान् एव। तो एवम् अत्रापि तथैव यदा अत्र इडागमः सञ्जातः तर्हि तस्य प्रतिषेधस्य यत् कथनं तत् निष्प्रयोजनमेव। एतच्च प्रयोजनं पूर्वस्मादपि विधौ अस्थानविद्भावे इति अनाश्रित्य एव कथितम् इत्येवं कैयटेन अत्र प्रतिपादितम्। अत्र सेड्ग्रहणाभावे ये दोषाः ते उत्थाप्यन्ते साम्प्रतम्। अत्र तावत् वार्तिककारः कथयति अवचने हि णिलोपे इष्टप्रतिषेध प्रसंगः। अक्रियमाणे षेड्ग्रहणे यदा षेड्ग्रहणं न क्रियते केवलं निष्ठायाम् इत्येव सूत्रम् अस्ति तदा किं स्यात्। तदा अक्रियमाणे षेड्ग्रहणे णिलोपे कृते यदा णेर्लोपः भवति तदा अत्र एकाचः प्रतिषेधः अत्र प्रवर्तेत। एकाचः प्रतिषेधः प्रसज्येत। अर्थात एकाचत्वात् तत्र अणेर्लोपः न भवेत् नाम इति तस्य तात्पर्यं वर्तते। इति धिया अत्र उक्तं वर्तते। अतः अत्र कथयति यत् तत्र कारितं हारितम् इति। यदा णेर्लोपः भवति निष्ठायां सेट् इति सूत्रेण तदा कारितं हारितं भवति। णेर्लोपः न स्यात् चेत् तर्हि कारयितं हारयितम् इति रूपं स्यात्। यतोहि अत्र गुणे आयादेशे कृते सति कारयितं हारयितम् इति स्यात्। यतोहि अत्र अणेर्लोपः क्रियते तेन कारितं हारितम् इति भवति इडागमस्य सत्त्वात् अत्र। एवं तर्हि नार्थः षेड् ग्रहणेन नापि सूत्रेण यदा एतदर्थमेव करणीयं तर्हि अत्र सेट् ग्रहणस्यापि प्रयोजनं किमपि नास्ति। एतस्य निष्ठायां सेट् इति सूत्रस्यापि न किमपि प्रयोजनमास्ति। प्रश्नः भवति कथं भवान् इत्थं वदति नार्थः सेट् ग्रहणे नापि सूत्रेण। उच्यते सप्तमे योग विभागः करिष्यते। अत्र सप्तमे योग विभागः करिष्यते। कीदृशः योग विभागः करिष्यते। निष्ठायां सेट् इत्यत्र सप्तम्यन्तं पदं निष्ठायाम् इति तत्र योग विभागः भवति। अर्थः का भवति निष्ठायाम् इट् न भवति। निष्ठायाम् इट् न भवति। अनन्तरं णेः इत्युच्यते। ण्यन्तस्य निष्ठायां नेट् भवति। ण्यन्तस्य निष्ठायां न इट् भवति अर्थात् इट् न भवति। कारितं हारितम् इट् न भवति इत्यर्थः। वस्तुतः व्याकरणशास्त्रे तत्र लोपो नाम तस्य
लोपोद्देश्यस्य अनुत्पत्तिरेव इति सिद्धान्तः। यतो हि अन्यथा शब्दानित्यत्ववाद प्रसंगः प्रसज्येत। एतस्य लोपः भवति अर्थात एतस्य विधानमेव न भवति इति। किन्तु तत्र शिष्यबोधनार्थम् अत्र लोपः भवति इत्युच्यते। एवमेव स्थान्यादेशभाव प्रसंगः भवति। अत्र पचति इत्यस्थाने पचति इति भवति। एवं रामसु इत्यस्य स्थाने रामः इति आदेशः भवति, न तु सुघटकस्य उकारस्य संज्ञा पुनः सत्स्य ऋत्वं, केवलं तत्र बोधनार्थम्। अतएव अत्र विषये वाक्यपदीयकारः कथयति असत्ये वर्तमने स्थित्वा ततः सत्यं समीहते। तस्य कारणम् एवं वर्तते। अतएव सर्वे सर्वपदादेशाः दाक्षीपुत्रस्य पाणिनेः एकदेशविकारे हि नित्यत्वं नोपपद्यते इत्युक्तं वर्तते महाभाष्ये। तो इत्थं शब्दनित्यत्ववादे तत्र लोपो नाम अनुत्पत्तिरेव। अतएव अत्र भाष्यकारः कथयति ण्यन्तस्य निष्ठायां नेट् भवति। षेट् निष्ठा परे अत्र इडागमः एव न भवति। तेन कारितं हारितं भवति। णेर्लोपः न भवति। णि तो भवति किन्तु ण्यन्तस्य निष्ठायां न इट् भवति, इडागमः एव न भवति। ततः वृत्तम् इति च निपात्यते। किं निपात्यते? णेर्निष्ठायां लोपो निपात्यते। निष्ठायां णेर्लोपः भवति न वृत्तम् इति जायते। किं प्रयोजनं? नियमार्थम्। नियमार्थमत्र वर्तते। कीदृशः नियमः भवति? अत्रैव निष्ठायां णेर्लोपो भवति नान्यत्र। अर्थात वृत्तम् इत्यत्रैव निष्ठा परे णेर्लोपः भवति, अन्यत्र न भवति। वो अन्यत्र न भवति। कारितं हारितम् इत्यादिषु स्थलेषु। तर्हि प्राप्नोति वर्तितमन्नं वर्तिता भिक्षा। अत्र इडागमस्य निषेधः अत्रापि स्यात्। उच्यते ततः अध्ययने चेद् वृत्तिर्वर्तते तदा भवति। यत्र अध्ययने तर्हि तत्र तु भवति, तत्र णेर्लोपः न भवति इत्यर्थः। तो एवं वृत्तेरध्ययने इत्युक्तमस्ति। एतद्विषये णेरध्ययने वृत्तम् इति योगं विभज्य अत्र योगत्रयम् उच्यते। प्रथमा योगः यथा पूर्वोक्तं निष्ठायाम्, अनन्तरं णेः, अनन्तरं वृत्तेरध्ययने, णेरध्ययने वृत्तम्, अध्ययने वृत्तम् इत्यर्थः। तो इति योगं विभज्य योगत्रयम् अत्र क्रियते। अत्र क्रमविपर्यश्च आश्रियते। णेः इत्येकः योगः, तत् निष्ठायां नेट् इति वर्तते। ततः वृत्तम् इति द्वितीयः योगः। णिलोपनियमार्थो गुणप्रतिषेधार्थश्च अनेक प्रयोजनत्वात् निपातानां। यतो हि यानि निपातनानि भवन्ति तेषाम् अनेक प्रयोजनं भवति, न केवलं एकमेव प्रयोजनम्। अथवा वृत्तम् इति एकशेषाश्रयणात् एकस्य नियमार्थत्वम् अपरस्य गुणनिषेधार्थत्वं भवति। अत्र वृत्तम् अत्र आवृत्तिः क्रियते। तेन एकः वृत्तम् इति शब्दः एकशेषाश्रयणात् भवति। नियमार्थत्वम् एकस्य अपरस्य च गुणनिषेधार्थत्वं। ततः अध्ययने इति तृतीयः योगः। वृत्तशब्दस्य अर्थविशेष नियमार्थः, अर्थात अर्थविशेषे एव अयं नियमः प्रवर्तते, सर्वत्र न प्रवर्तते इत्यर्थः। वृद्धिरामे श्रीधीनाम् उपसंख्यानं सार्वधातुकत्वात् वृद्धि धातु, रम धातु, श्रद्ध धातु एतेषाम् उपसंख्यानं करणीयम्। किमर्थम् उपसंख्यानं करणीयं? किं कारणं?
सार्वधातुकत्वात् सार्वधातुकत्वात् अत्र करणीय। वर्धन्तु त्वा सुष्ठुतयो गिरो मे, अत्र वर्धन्तु इत्युक्तं। कथं? णेर्लोपस्य सत्त्वात्, अन्यथा वर्धयन्तु इत्येवं प्राप्ते। एवं बृहस्पतिष्ट्वा सुम्ने रमणातु, अत्र रमयतु इत्येवं प्राप्ते, किन्तु रमणातु इति भवति। अग्ने शर्ध महते सौभगाय, अत्र अग्ने शर्ध इति लिखितं वर्तते, वस्तुतः शर्धय इति उक्तमस्ति। एवं रूपेण अत्र विशिष्ट रूपं प्रतिपादितं वर्तते। प्रश्नः भवति, तर्हि यादृशं प्रतिपादनं भवता अत्र कथितं, किं तद्वक्तव्यं वा, स्वीकरणीयं वा? उच्यते न वक्तव्यम्। वृद्धिरामि श्रीधीनाम आर्धातुकत्वात् सिद्धम। वृद्धधातु, रमधातु, श्रीर्धधातु या श्रीधातु, धीधातु एतेषाम् आर्धातुकत्वात् सिद्धं भवति। प्रश्नः भवति, कथम् आर्धातुक संज्ञा एतेषां स्यात्? यतो हि आर्धातुक संज्ञा विधायकं यत् शास्त्रं वर्तते, आर्धातुकं शेषः, तेन कथम अत्र भवितुमर्हति? उच्यते कथम आर्धातुकत्वम्? अन्ये हि धातु प्रत्ययाः उभयतः छन्दसि दृश्यन्ते। कथम आर्धातुकत्वम् इति प्रश्नः। समाधानं किं भवति? अन्येपि हि धातु प्रत्ययाः उभयतः छन्दसि दृश्यन्ते। उभयतानां तेषाम् आर्धातुक संज्ञापि भवति, सार्वधातुक संज्ञापि भवति छन्दसि विषये। तो एवं एतस्य विषये प्रतिपादनं भगवता भाष्यकारेण सम्यक्तया अत्र कृतं वर्तते। अग्रे तावत् सूत्रं वर्तते, अयामन्ताल्वायेत्न्यश्नुषो इति सूत्रं वर्तते। एतत् सूत्रस्य विषये कीदृशं प्रतिपादनं वर्तते? काशिका ग्रन्थे तावत् पश्यामः। काशिका ग्रन्थ काशिकाकारः कथयति, आम अंत आलु आय इत्नु इष्णु एतेषु प्रत्ययेषु परेषु णेः अयादेशः भवति। णेः अयादेशः भवति। यथा कार्याञ्चकार, अत्र ण्यन्तकारी धातोः अत्र आम प्रत्यय कारी आम इति भवति। गुणे आदिशे कारयाम इति जायते। अत्र क्री इत्यस्य अनुप्रयोगे कार्याञ्चकार इति भवति, एवमेव हार्याञ्चकार इति भवति। अत्र आम। एवं अंत इत्यस्य गण्डयन्तः, गडि धातुः अत्र अंत इति शब्दः वर्तते। कथं भूतः अयम् अंत इति शब्दः? तदा उच्यते, अत्र गडि भूषायां धातोः अत्र औणादिकः झच प्रत्ययः भवति। झच प्रत्ययः तत्स्थाने झोन्ता हि सूत्रेण अन्तादेशो भवति। तेन अत्र गण्डयन्त इति भवति। अन्त इत्यादेशे मण्डयन्त इति भवति। अत्र सु प्रत्यये धातु संज्ञा क्षम्यताम्, अत्र प्रातिपदिकादि स्वादिकारे कृते स्थिति गण्डयन्तः मण्डयन्तः। एवं आलुच प्रत्यय स्पृहि इति ण्यन्त। अत्र गडि यन्त, गडि अन्त, मडि अन्त इत्यत्र डी घटकस्य इकारस्य णेः अत्र गुणः भवति, अयादेशः भवति। तेन गण्डयन्तः मण्डयन्तः। एवं ण्यन्त स्पृहि धातोः आलुच प्रत्ययः, गृहि धातोः ण्यन्त गृहि धातोः आलुच प्रत्ययः, अत्रापि
अयादेशे कृते सति अनेन सूत्रेण गृह्यालु स्पृह्यालु एवं तत्र आय इत्यत्र आय प्रत्ययन्तः स्पृह धातुः यदा आय इति प्रत्ययः भवति तदापि तत्र अत्र किं जायते तत्र किं भवति अत्र स्पृह आय इति वर्तते शब्दः तत्र अनेन सूत्रेण णेः अयादेशे कृते सति स्पृहयायः इति रूपं जायते एवं गृह्यायः इति वदति एवं इत्नु प्रत्ययः इष्णु प्रत्ययः अत्रापि गुणे अयादेशे स्तनयित्नुः पोषयिष्णुः एवमेव अत्र इष्णुस् प्रत्ययिस् पोषयिष्णुः पारयिष्णवः एतानि रूपाणि भवन्ति अत्र न इति वक्तव्ये अयादेशवचनम् उत्तरार्थम् अत्र अयादेशः कथनं कथं वर्तते अत्र तु न इति वक्तव्य अर्थात् न इति भवति अर्थात् णिलोपः न भवति इति कथयत् इति अकथयन् अत्र न इति कथितम् अर्थात् अयादेशवचनम् अयादेशः भवति अत्र णेर्लोपः न भवति तो एवं अयादेशः कैसे वर्तते उत्तरसूत्रेषु अनुवृत्त्यर्थं वर्तते तो एवं काशिका ग्रंथे एतस्य सूत्रस्य विषये विवेचनं जातम् अधुना वयं भाष्यदृष्ट्या विचारयामः भाष्यकारः अत्र किं कथयति भाष्यकारः कथयति पूर्वं प्रश्नं वदति अत्र तनुः प्रत्यय विषये अत्र प्रश्नः जायते यत् किं पुनः अयं तनुः आहुषुत इत्नुः अत्र प्रत्ययः कः तनुः इति प्रत्यय आहुषुत इत्नुः इति प्रत्यय यद्यपि तनौ अयामान्त्वाल्यतिष्णुषु इति निर्देशानुपत्ति यदा तनौ इति प्रत्ययः उच्यते तर्हि आयामान्तल्वा इत्निष्णुषु अत्र स्वरूपं न स्यात् यः निर्दिष्टः तस्य अनुपत्तिः स्यात् तथापि युक्ता युक्तत्वापेक्षः विचारः कः प्रत्ययः इति आश्रयितुम् अत्र अयं विचारः युक्तः कः न युक्तः तद्विषये विचारः प्रवर्तते अथवा इत्नु प्रत्ययो वा तनु प्रत्ययो वा इति विषयेपि वक्तुं शक्यते यत् अत्र शास्त्रकारेण कदाचित् इडागमः तत्र स्वीकृतः इत्नुः इति भवति अथवा कृते इडागमः तनुरिह निर्दिष्टः अथ प्रत्ययः एव इति विचारः अर्थात् इत्नुः इत्यत्र इकारः यः कथितः वर्तते सः इडागमस्य वर्तते आयुषुति घटकः एव प्रत्ययः तत्र कथितः वर्तते इति विचारद्वयम् आयाति अत्र विचार्यते तनौ सति इट्णेर् गुणो वक्तव्यः गद इत्नुः स्तन इत्नुः इति अर्थात् यदा अत्र प्रत्ययत्वेन अत्र तनु प्रत्ययः इति आश्रियते तनु प्रत्ययः तनु तदा अत्र यदा इडागमः स्यात् तर्हि ऋणेर् गुणः वक्तव्यः तेन गदयित्नुः स्तनयित्नुः इति एव रूपेण स्यात् अतः अत्र किं करणीयं तदा उच्यते अस्तु तर्हि इत्नुः इत्येव प्रत्ययः स्यात् भवति नाम यदा उच्यते अत्र
तत्र तनाविटि गणेर्गुणवचनम् इति वार्तिकमस्ति। तद्विषये तु अत्र भाष्यकारेण प्रतिपादनोक्तनौ सति इति णेर्गुणः वक्तव्यः गदयित्नु स्तनयित्नु अस्तु तर्हि इत्नु इति करणीयः न तु तनुः इति। तदा उच्यते तानि हृषि इत्यत्र यदि तनुः विधीयते तदा तस्य इडि कृते अत्र णेरिति णेर्लोपः न स्यात्। कित्वा तु गुण प्रतिषेधे प्राप्ते गुणो विधेयः अत्र वर्तते इत्येवम् अत्र कैयटेन प्रतिपादितम्। अतः अत्र इत्नुः न पठनीयः, किन्तु यदा एते दोषाः अत्र प्रदत्ताः तेन उच्यते अस्तु तर्हि इत्नुः इति स्वरूपं तनुः इति स्वरूपं न भवेत्। तदा इत्नुः इति स्वरूप विषये पुनः विचारः भवति। तनौ प्रत्ययान्तरकरणं यदि इत्नुः इति प्रत्ययान्तरम् अर्थात् भिन्नः प्रत्ययः अत्र क्रियते अयादेशे चोपसंख्यानं कर्तव्यम् अर्थात् अयादेशे णिलोपस्य प्रसंगात् अत्र तथा पाठः करणीयः। अपूर्वः पाठः अत्र नहीं, तत्र सूत्रे पाठः उच्यते न तु अपूर्ववचनम् अत्र करणीयम् इत्यर्थः इति भाष्यकारस्य आशयः। तदा उच्यते अत्र भाष्यकारः यत् प्रतिपादितवान् यत् अयादेशे चोपसंख्यानं कर्तव्यम् इति तद्विषये कैयटः तस्य निराकरणं कृतवान्। किन्तु अत्र भाष्यकारः तत्र दत्तान् सर्वानपि दोषान् तत्र स्वीकृत्य वदति उभयं हि क्रियते न्यास एव अर्थात क्नु इत्यपि कर्तुं शक्यते इत्नु इत्यपि कर्तुं शक्यते न कश्चन दोषः उभयत्र। एवं रूपेण अत्र प्रतिपादितं वर्तते। अत्र भाष्यकारेण अग्रे तावत् सूत्रं वर्तते ल्यपि लघु पूर्वात् इति सूत्रं वर्तते। एतस्य सूत्रस्य विषये वयं विचारयामः। पूर्वं तावत् जय श्री राम काशिका दृष्ट्या काशिकाकारः कथयति ल्यपि परतः लघु पूर्वात् वर्णात् उत्तरश्रेणेः अयादेशः भवति प्रणमय्य पर पूर्वक नाम धातु ण्यन्त नाम धातु तत्र क्त्वा प्रत्ययः क्त्वा प्रत्ययस्य स्थाने अत्र ल्यप् भवति। तेन प्रणम अय प्रणमि या तस्य लेपिति या इति भवति। अत्र अनेन सूत्रेण लेप् लघु पूर्वात् इत्यनेन सूत्रेण यदा णेः अयादेशः भवति तर्हि प्रणमय य इति जायते। वर्णसमये सति प्रणमय्य एवं प्रतमय्य एवं दम धातुः प्रदमय्य शम धातुः प्रशमय्य संपूर्वक दम धातुः संदमय्य गतः इत्येवम् एते प्रयोगाः अत्र भवन्ति। एवं भिद धातुः प्रभे प्रभे भिदय्य गतः अत्र प्रपूर्वक भिद धातोः यङन्ते यङन्तात् अत्र प्रभे भिदय्य गतः इति एवं प्रगणय्य गतः अत्र गण धातुः वर्तते तस्य अत्र गणना क्रियते। ह्रस्व यलोपात् लोपानाम् असिद्धत्वं न भवति। यदा ह्रस्व भवति यदा यलोपः भवति तदा ह्रस्व यलोपानां ह्रस्व यलोपात् लोपानां सिद्धत्वं न भवति। ह्रस्व यलोपात् अत्र लोपानाम् असिद्धत्वं न भवति। कथं
असमानाश्रयत्वात् असमानाश्रयात् भिन्नाश्रयत्वात् इत्यर्थः। ह्रस्वादयो हि णौ ल्यपिणेरयादेशो भवति, अर्थात णी परे ह्रस्वादयः भवन्ति, ल्यपि परे णेः अयादेशः भवति, एवं रूपेण भिन्नाश्रयता वर्तते। प्रश्नः भवति लघु पूर्वात् इत्यस्य किं तात्पर्यं? तदा उच्यते अप्रात्यगतः। अत्र लघुपूर्वत्वं नास्ति, अत्र गुरुपूर्वत्वम् अस्ति इति कृत्वा एतस्य प्रवृत्तिर्नैव जायते। तो एवं अत्र महान् विचारः सञ्जातः। ल्यपि लघुपूर्वात् इति सूत्रस्य यः विचारः सः अधिकः वर्तते इति कृत्वा श्वः एतस्मिन् विषये वयं विचारयामः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।